तर्हि अद्य अस्माकं सूत्रम् अस्ति, चर्चाविषयः अस्ति आं वदन्तु। आम् आं सत्यं चकार आं लब्धः सः, अहं विस्मृतवती आसं। पश्यन्तु, चकार तत्र समुच्चयार्थः अस्ति इति काशिकायाः मूले नहीं पदमञ्जर्यां प्रायः लिखितमस्ति। समुच्चयार्थश्चकारः पुनः तत्र लिखितं न केवलम् अभ्यासे भवन्ति अपितु खरि च इत्युक्ते खरि परे अपि झलां चर्तुं भवति। इतः पूर्वम् अभ्यासे चर्चा इति सूत्रमस्ति। तर्हि अभ्यासे झलां चर्तुं विधीयते तेन सामान्येन किमपि अन्यत् निमित्तं नेच्छन्ति, किन्तु खरि च इत्यत्र खरि परे झलां चर्तुं विधीयते। तदर्थम् एव अत्र चकारः स्वीकृतः अस्ति समुच्चयार्थः। इत्युक्ते अभ्यासे तु झलां चर्तुं भवत्येव, किन्तु खरि परे अपि झलां चर्तुं भवति इति बोधयितुम् एव अत्र चकारः। चकारस्य अर्थः अत्र समुच्चयः। अस्तु, खरि परे अपि झलां चर्तुं भवति इति चकारबलेन अर्थः ज्ञायते। स्पष्टं खलु? पुनः द्वितीया जिज्ञासा अस्ति। द्वितीया जिज्ञासा आसीत् झरो झरि सवर्णे इत्यत्र प्रायः हिमांशुना पृष्टम् आसीत्। हिमांशुः पृष्टवान् यत् झरो झरि सवर्णे इत्यत्र सवर्णग्रहणं न कुर्मः चेत् को दोषः इति पृष्टम् आसीत् खलु? अयं प्रश्नः आसीत्। हिमांशु अस्ति अद्य? हिमांशु जी भवान् अस्ति वा? मन्ये इदानीं नास्ति। कक्षायाः अन्ते एषः विषयः तर्हि चर्चयिष्यते यदा स आयास्यति। अस्तु, तर्हि अद्य विषयम् आरभामहे। तर्हि अस्माकं सूत्रम् अस्ति झयोः अन्यतरस्यां। किं सूत्रम् अस्ति? झयोः अन्यतरस्याम्। अस्तु, अत्र प्रथमं पदम् अस्ति झयः इति। झयः, पुनः हः अस्ति, पुनः अन्यतरस्याम् अस्ति। अन्यतरस्याम् अस्ति। अन्यतरस्यां शब्दस्य को अर्थः? विकल्पः अस्ति। अतः विकल्पेन भवति विधिरियम्। अस्तु, वा लेखितुं शक्यते, विकल्पेन भवति। अस्तु, पुनः झयः अस्ति, हः अस्ति। सम्यक् खलु? पुनश्च अत्र उदः स्था स्तम्भोः पूर्वस्य इति सूत्रात् पूर्वस्य इति पदम् अनुवर्तते। किं पदम् अनुवर्तते? पूर्वस्य। कुतः आगच्छति पदमिदं? कुतः आगच्छति? उदः स्था स्तम्भोः पूर्वस्य इति सूत्रात् पूर्वस्य इति पदम् आगच्छति। स्पष्टं खलु? कस्मात् सूत्रात् आगतं पदमिदं? आम्, तर्हि उदः स्था स्तम्भोः पूर्वस्य इत्यतः पूर्वस्य इति पदम् आगतं। पुनश्च एकं सूत्रम् अस्माभिः अस्य उदः स्था स्तम्भोः पूर्वस्य इति सूत्रस्य अर्थप्रसङ्गे चर्चितम् आसीत् अनुस्वारस्य यै परसवर्णः। अस्तु, एतत् सूत्रम् आसीत् खलु? तर्हि एतत् अनुस्वारस्य यै परसवर्णः यत् सूत्रम् आसीत्, तस्मात् सवर्णः इत्यस्य तत्रापि अनुवृत्तिः आसीत्। तथैव अत्रापि सवर्णः इति पदम् अनुवर्तते। कुतः आगच्छति? अनुस्वारस्य यै परसवर्णः इति सूत्रात् आगच्छति। सवर्णः एतद् आगतम् अनुस्वारस्य यै परसवर्णः। अस्तु, अस्मात् सूत्रात् पुनः उदः स्था स्तम्भोः पूर्वस्य इत्यतः पूर्वस्य इति पदम् आगतम्। अस्तु, अत्र अस्माभिः तत्रापि विचारितः आसीत्, यतोहि अत्र यै परसवर्णः, परसवर्णः इति पदम् अस्ति सूत्रे। अस्ति खलु?
परसवर्णः इति पदमस्ति। तर्हि सवर्णः इत्यस्यैव केवलम् अनुवृत्तिः कथं भवितुम् अर्हति? तदानीमपि मया उक्तमासीत् अत्र एकदेशे एव स्वरितत्वप्रतिज्ञा अस्ति। अस्तु, उक्तमासीत् खलु परसवर्णः इत्यत्र सवर्णः इत्यत्रैव स्वरितत्वप्रतिज्ञा अस्ति, अतः सवर्णः इत्यंशमात्रः अनुवर्तते, इत्यंशमात्रम् अनुवर्तते। सम्यक् खलु? तर्हि अत्र सवर्णः इति पदम् आगच्छति, पूर्वस्य इति पदम् आगच्छति। एवं प्रकारेण पदचतुष्टयं भवति। एतत् मार्जयामि, स्पष्टं खलु? अत्र पश्यामः, झयः इत्यत्र का विभक्तिः? आं वदन्तु। स्वरितत्वं किं भवति? चिह्नं भवति। स्वरितत्वं चिह्नं भवति। तत् व्याकरणशास्त्रे पाणिनिना या सूत्रसंरचना कृता, तत्र अत्र ऊर्जकं योजनीयम्। तत्र स्वरितत्वप्रतिज्ञायाः एका व्यवस्था कृता। स्वरितत्वप्रतिज्ञया स्वरितेनाधिकारः इति एकं सूत्रम् अस्ति। अस्तु, तेन स्वरितेन अतिरिक्तं कार्यं क्रियते, अधिकं कार्यं क्रियते, अथवा सामान्य भाषायां वदामः चेत् स्वरितत्वप्रतिज्ञया उत्तरत्र तस्य पदस्य सम्बन्धः भवति। वयं स्वेच्छया कस्यापि पदस्य इतस्ततः सम्बन्धं कर्तुं न शक्नुमः अत्र व्याकरणशास्त्रे, अपि तु यस्य सम्बन्धः भवति। यथा पूर्वस्य इति पदम् आगतं खलु अत्र, तर्हि अत्र पूर्वस्य इत्युक्ते उदस्थः स्तम्भोः पूर्वस्य इति सूत्रे पूर्वस्य इत्यत्र स्वरितत्वप्रतिज्ञा अस्ति, अत एव एतत् पदम् आगच्छति। एतद् अस्माभिः व्यवहारेण ज्ञायते। एवं कुत्रापि लिखितं नास्ति यत् अत्र स्वरितत्वप्रतिज्ञा, अत्र स्वरितत्वप्रतिज्ञा, किन्तु यस्य कस्यापि अनुवृत्तिः भवति, उत्तरत्र सम्बन्धः भवति, सामान्येन तत्र स्वरितत्वप्रतिज्ञा अस्ति इति ज्ञायते। अस्तु, तर्हि पूर्वस्य इत्यत्रापि स्वरितत्वप्रतिज्ञा अस्ति, अत एव आगतं। पुनः सवर्ण इत्यपि पदं स्वरितत्वप्रतिज्ञा बलात् आगतम्। पूर्वस्य इति पदम् एतत् उदस्थः स्तम्भोः पूर्वस्य इति सूत्रात्, पुनः सवर्णः इति पदम् अनुस्वारस्य यै परसवर्णः इति सूत्रात् परसवर्णः इत्यस्य एकदेशः सवर्णः अनुवर्तते। किमर्थं? तस्य हेतुः दीयते। अत्र परसवर्णः इति सम्पूर्णपदे स्वरितत्वप्रतिज्ञा नास्ति, अपि तु केवलं सवर्णः इति पदे एव स्वरितत्वप्रतिज्ञा अस्ति। अस्तु, इदानीम् अग्रे चलामः। झयः इत्यत्र पञ्चमी विभक्तिः वर्तते। हः। हः इति षष्ठ्यन्तं पदमस्ति। ह इत्यस्य पुनः पूर्वस्य सवर्णः अस्ति। अत्र समासं कुर्मः चेत् पूर्वसवर्णः लेखितुं शक्यः खलु? पूर्वस्य सवर्णः पूर्वसवर्णः। अस्तु, तर्हि झयः इति पञ्चम्यन्तं पदमस्ति, अतः अत्र का परिभाषा आयास्यति? तस्मादित्युत्तरस्य। तर्हि झयः इति पदस्य का अर्थः भविष्यति? झयः, आम्, झयः परस्य। तर्हि परस्य केवलं लिखामि, अत्र झयः अस्ति एव। अस्तु, झयः परस्य। पुनः हः इति षष्ठ्यन्तं पदमस्ति, अतः का परिभाषा आयास्यति? आम्, तर्हि अस्य अर्थः कः भविष्यति? हः इत्यस्य आम्, हः इत्युक्ते हकारस्य स्थाने अथवा हस्य स्थाने इत्यपि वक्तुं शक्नुमः। यदि उच्चारणार्थ अकारं योजयामः तत्र, तर्हि हस्य इति रूपमपि चालयितुं शक्नुमः। तर्हि अत्र हकारस्य स्थाने लिखामः स्पष्टतायै। हकारस्य स्थाने। इदानीं पूर्वसवर्णः अस्ति, अतः एतत् प्रथमान्तं पदमस्ति खलु? पूर्वसवर्णः इति प्रथमान्तं पदमस्ति, अतः कस्य बोधकः?
आदेशस्य बोधकः, तर्हि पूर्वसवर्णः अत्र आदेशः भवति। अस्तु, आदेशः एवं प्रकारेण पश्यन्तु, प्रथमः अंशः अयमस्ति, झयः परस्य पुनः हकारस्य स्थाने पूर्वसवर्णः आदेशः भवति। अयमेव सूत्रार्थः अस्ति। अस्तु, आम् वदन्तु। एतत् मया उक्तं खलु, अनुस्वारस्य यै परसवर्णः इति सूत्रमस्ति एकम्। एतत् लिखन्तु एव, अनुस्वारस्य यै परसवर्णः अस्ति, यै परसवर्णः। एतत् सूत्रं यद्यपि अस्माकं इदानीं पाठे नागतमेव, किन्तु अष्टाध्यायीक्रमे एतेषां सूत्राणां लाभः भवति, ततः पदस्य अनुवृत्तिः भवत्येव, परसवर्णः। अस्तु, इतः सवर्णः इति पदम् अत्र आगच्छति, सम्यक् खलु? पूर्वस्य इति पदं कुतः आगतम्? एतत् वदन्ति वा? आम्, सत्यं। तर्हि पूर्वस्य सवर्णः, पूर्वसवर्णः इदानीं स्पष्टं खलु? पूर्वसवर्णः आदेशः, अतः झयः परस्य हकारस्य स्थाने पूर्वसवर्णः आदेशः भवति। अयमेव सूत्रार्थः अस्ति। पुनश्च सूत्रे अन्यतरस्याम् इति पदम् अस्ति, अतः झयः परस्य हकारस्य स्थाने पूर्वसवर्णः विकल्पेन भवति। एतत् सम्पूर्णसूत्रस्य अर्थः आगच्छति। स्पष्टं खलु? अस्य अर्थः स्पष्टः? अस्तु, तर्हि अस्य परिस्थितिं पश्यामः। अत्र पश्यन्तु, अत्र झय अपेक्षितः। झय इत्युक्ते झय प्रत्याहारः अपेक्षितः। अस्तु, झयः, झय इत्यस्य षष्ठ्यन्तं रूपमासीत् खलु, अतः झय इति प्रत्याहारः अपेक्षितः। तदनन्तरं हकारः अपेक्षितः। अस्तु, अस्य हकारस्य पूर्वसवर्णः भवति। कः आदेशः भवति? कः आदेशः भवति? वदन्तु। आम्, पूर्वसवर्णः आदेशः भवति। कस्य स्थाने? हकारस्य स्थाने। कीदृशस्य हकारस्य स्थाने पूर्वसवर्णः भवति? सः हकारः कीदृशः भवेत्? आम्, झय परे भवेत्। झय प्रत्याहारस्थ वर्णानन्तरं हकारः भवेत्। तदानीं तस्य स्थाने पूर्वसवर्णः आदेशः भवति। किन्तु अयं पूर्वसवर्णः विकल्पेन भवति, अतः एकस्मिन् पक्षे भवति, एकस्मिन् पक्षे न भवति। सम्यक् खलु? सम्यक् स्पष्टमस्ति? तर्हि इदानीम् उदाहरणं पश्यामः। पूर्वसवर्णस्य अर्थं वयं जानीमः एव। अस्य यः सवर्णः भविष्यति इत्युक्ते झय प्रत्याहारे यः वर्णः अत्र भविष्यति, तस्य यः सवर्णः, तेषु मध्ये हकारस्य येन सह अधिकम् आन्तर्यं भवति, आन्तर्यतमत्वं भवति, अन्तर्तमत्वं भवति हकारस्य, स एव आदेशरूपेण विधीयते। पश्यन्तु, अत्र पश्यामः, सामान्येन विचारयामः पूर्वं। झय प्रत्याहारे कः वर्णः आगच्छति? तर्हि वर्गाणां चतुर्थः, तृतीयः, द्वितीयः, प्रथमश्च अक्षरः आगच्छति खलु। झय प्रत्याहारे चतुर्थः, तृतीयः, द्वितीयः, प्रथमः। यतोहि कपय पर्यन्तं कप एवं प्रथमाक्षराणां समाप्तिः भवति। पुनः श, श, स, एतत् सकारत्रयं, पुनः हकारः अस्ति। पुनः झ इत्यतः झभय, झभ इत्यतः चतुर्थाक्षराणाम् आरम्भः भवति। अतः चतुर्थः, तृतीयः, द्वितीयः, प्रथमः, एतानि अक्षराणि तत्र अन्तर्भूतानि भवन्ति झय प्रत्याहारे।
पुनः वयं पश्यामः सर्वोऽपि वर्गः आगतः चेत् इदानीं पश्यन्तु कवर्गः अस्ति सामान्येन वर्गाणां प्रथम द्वितीय तृतीय चतुर्थाक्षरः आगच्छति चेत् एतत् आगच्छति पञ्चमाक्षरः नागच्छति अत्र यतोहि यमगणनम् इतः पूर्वमेव अस्ति पुनः च छ ज झ पुनः ट ठ एतत् लौकिकक्रमेण यदा लिखामः हलन्तं सर्वत्र योजनीयम् अस्तु ट ठ पुनः किमस्ति वदन्तु तकारः आम् सर्वत्र हलन्तं योजयन्तु चिन्ता नास्ति आम् एतानि अक्षराणि आगच्छन्ति खलु झ प्रत्याहारे अस्तु यतोहि वर्गाणां प्रथम द्वितीय तृतीय चतुर्थाक्षराणि आगच्छन्ति अतः एतानि अक्षराणि आगच्छन्ति तत्र इदानीं पश्यामः इदानीम् अपि कस्य झयः स्थाने कः आदेशः भवतु हकारस्य स्थाने झय प्रत्याहारस्य कः सवर्णः भवेत् एतदर्थम् अस्माभिः कस्य सूत्रस्य आश्रयः स्वीकरणीयः कस्य सूत्रस्य सहयोगः स्वीकरणीयः अत्र स्थानेन्तरतमः इत्यस्य अस्तु स्थानेन्तरतमः सम्यक् खलु अस्य सूत्रस्य अस्माभिः सहकारः स्वीकरणीयः आदेशनिश्चयाय अस्तु तर्हि स्थानकृतम् आन्तर्यं मेलयामः चेत् केवलं कवर्गेन सह एव हकारस्य आन्तर्यम् अस्ति हकारस्य उच्चारणस्थानं किं वदन्तु किं सूत्रं वदति एतत् तत् स्मर्यते खलु अपूर्वविसर्जनीयानां कण्ठः तर्हि यदि उच्चारणस्थानं वयं मेलयामः तर्हि केवलं कवर्गेन सह एव अस्य साम्यं भवति अस्तु तर्हि अन्यत् यत्किमपि झयवर्णः भविष्यति तस्य सवर्णत्वम् अस्माभिः न लप्स्यते एवं कृत्वा इत्युक्ते कवर्गस्य कवर्गः एव सवर्णः खलु अतः अस्माभिः स्थानमेलनेन अत्र कार्यं न चलिष्यति यतोहि अन्ये वर्गाः ये सन्ति चवर्गः अस्ति टवर्गः अस्ति तवर्गः अस्ति पवर्गः अस्ति तत् तेन त्यक्तं भवति स्थानमेलनेन यतोहि कवर्गेन सह एव हकारस्य साम्यम् अस्ति केवलम् अतः स्थानमेलनेन इदानीम् कः आदेशः भवतु इति निश्चयः न भवितुम् अर्हति पुनश्च प्रयत्न इत्युक्ते स्थान अर्थ प्रमाण गुणकृतम् आन्तर्यं तत्र स्वीक्रियते अर्थकृतं वयं मेलितुं शक्नुमः वा वदन्तु कथम् अर्थकृतं किमर्थं न मेलितुं शक्यते वर्णानां सामान्येन अर्थः न भवति यदि भवत्यपि तर्हि यदि एकैकशः यदा अकारः वासुदेवः तथा यदि कस्यचित् वर्णस्य अर्थः निर्दिष्टः तर्हि अर्थसाम्यं वर्णयोः न भवितुम् अर्हत्येव पृथक् पृथक् एव अर्थः भविष्यति अथवा अनर्थकः वर्णः भविष्यति चेत् अर्थसाम्यं न शक्नोति अस्तु पुनः किम् अस्ति प्रमाणीकृतं साम्यम् अस्ति तृतीयम् अस्माकं किम् अस्ति प्रमाणीकृतं भवति खलु अत्र चतुर्विधं साम्यम् अस्ति स्थानकृतं पुनः अर्थकृतं पुनः किम् अस्ति वदन्तु इतः परं किं क्रियते प्रमाणकृतं पुनः गुणकृतं सत्यम् अतः चतुर्विधम् आन्तर्यम् अस्माभिः मेलनीयं भवति आदेशनिश्चयाय वयं चतुर्भिः प्रकारैः आदेशनिश्चयं कर्तुं शक्नुमः अत्र स्थानमेलनेन कार्यं न चलति अर्थमेलनेन कार्यं न चलति प्रमाणं मेलयामश्चेत् सर्वेषां प्रमाणं समानमेव भवति खलु कियान् प्रमाणम् अस्ति कियत् प्रमाणम् अस्ति एकैकस्य अक्षरस्य अर्धमात्रा अस्ति अस्तु तर्हि सर्वेषां हकारस्यापि अर्धमात्रा तथैव सर्वेषामपि अक्षराणाम् अर्धमात्रा एव अस्ति
अतः प्रमाणकृत आन्तर्येणापि अस्माकम् आदेशनिश्चयः न जातः। तर्हि कः अवशिष्टः इदानीं पश्यन्तु, गुणकृतम् आन्तर्यं। गुण इत्यनेन कस्य बोधः भवति? आम्, बाह्यप्रयत्नस्य। अस्तु, बाह्यप्रयत्न इत्युक्ते प्रयत्न सामान्यस्य भवति, किन्तु आभ्यन्तरं मेलयामश्चेत् सर्वेषामपि स्पृष्टं प्रयत्नम् अस्ति, यतोहि स्पर्शवर्णाः सन्ति खलु। अस्तु, एतेषां स्पृष्टं प्रयत्नं पुनः शल ऊष्माणः विपरीतम् ऊष्मणां भवति खलु। तर्हि हकारस्य पुनः एतस्य आभ्यन्तरप्रयत्नसाम्यं नास्ति, एतेषां भिन्नं पुनः हकारस्य भिन्नम्। अतः बाह्यप्रयत्नः मेलनीयः, बाह्यप्रयत्नः इदानीं मेलयिष्यते। अस्तु, इदानीं बाह्यप्रयत्नेन अस्माकं कार्यं प्रायः सेत्स्यति। अत्र पश्यन्तु, अत्र वर्गाणां प्रथम-द्वितीयाक्षराणां प्रायः कः बाह्यप्रयत्नः भवति? किं स्मर्यते खलु? विवार, श्वास, अघोष। अस्तु, पुनः एतेषां किं भवति? ग फलं न। आम्, संवार नाद घोष प्रयत्नवन्तः भवन्ति एते। संवार पुनः नाद पुनः घोष। पुनः अत्र पश्यन्तु, हकारस्य प्रयत्नः कः? आम्, संवार नाद घोष भवति अस्य। अस्तु, खरो विवार श्वास घोषाश्च हस संवारा नादा घोषाश्च। तर्हि हस मध्ये हकारः आगच्छति, संवार नाद घोष प्रयत्नवान् अस्ति अयम्। अतः अयं संवार नाद घोष प्रयत्नवान् अस्ति, तर्हि विवार श्वास अघोष प्रयत्नवन्तः न भविष्यन्ति एतस्य स्थाने। अतः एतद्द्वयं न भविष्यन्ति। अस्तु, अनयोः भेदः अस्ति, वर्गाणां प्रथम-द्वितीयाक्षराणां भेदः अस्ति हकारेण खलु। साम्यं केन सह अस्ति? संवार नाद घोषवन्तः भवन्ति वर्गाणां तृतीय-चतुर्थाक्षराणि। सम्यक् खलु? एतावता स्पष्टं? किन्तु अत्रापि आदेशद्वयं लभ्यते, प्रतिवर्गस्य आदेशद्वयं लभ्यते, तृतीयाक्षरं चतुर्थाक्षरं च। तर्हि हकारस्य स्थाने कः निश्चितः आदेशः भवतु इत्यस्य निश्चयाय अस्माभिः अस्य द्वितीयः विभागः अपि द्रष्टव्यः। कः विभागः? अल्पप्राणत्व महाप्राणत्व रूपविभागः। अस्तु, तर्हि अत्र तु विचारस्य आवश्यकता नास्ति, यतोहि एतत् न भवति स्पष्टं। पुनः अत्र विचारस्य आवश्यकता अस्ति। अत्र दकारस्य इत्युक्ते वर्गाणां तृतीयाक्षराणां कीदृशं भवति? अल्पप्राणत्वं भवति। अतः अयम् अल्पप्राणः अस्ति। अस्तु, पुनः एतेषां किं भवति? अल्पप्राणत्वं महाप्राणत्वं वा? महाप्राणत्वं भवति। अस्तु, महाप्राणत्वं भवति। इदानीं हकारस्य विचारणीयः। संवारनाद घोषवन्तौ तु तृतीयवर्णः अपि अस्ति, घोषवान् तृतीयवर्णः अपि, पुनः चतुर्थाक्षराणि अपि सन्ति, किन्तु अल्पप्राणवान् तृतीयाक्षरः पुनः महाप्राणवान् चतुर्थाक्षरः अस्ति। इदानीं हकारस्य अल्पप्राणत्वम् अस्ति, महाप्राणत्वं वा? महाप्राणत्वं। कथं? यणश्चाल्पप्राणाः पुनः शलश्च महाप्राणाः इत्येवं पङ्क्तिः अस्ति खलु। अतः अस्य महाप्राणत्वम् अस्ति। पुनः हकारस्य संवारनाद घोष महाप्राणत्वम् अस्ति इति कृत्वा संवारनाद घोष महाप्राणवान् यः भविष्यति स एव आदेशरूपेण अत्र आयास्यति। अस्तु, स्पष्टं खलु? तर्हि वर्गाणां चतुर्थाक्षराणि आदेशरूपेण अत्र भविष्यन्ति इति इदानीं निश्चयः जातः। तर्हि इदानीं पश्यन्तु, एतत् मार्जयामि।
एतावता स्पष्टं खलु? इदानीं पश्यन्तु कस्य वर्गस्य यदि झय प्रत्याहारे कवर्गस्य अस्ति किंचन अक्षरं कवर्गः यदि अस्ति झय प्रत्याहारस्थ वर्णेषु यदि कवर्गीयः अस्ति चेत् हकारस्य स्थाने घकारादेशः। यदि अत्र झय रूपेण चवर्गेषु आगतः वर्णः तिष्ठति चेत् हकारस्य स्थाने कः आदेशः? झकारादेशः। पुनः यदि टवर्गेषु मध्ये किंचन अक्षरं यदि झय प्रत्याहारे आगच्छति चेत् अत्र हकारस्य स्थाने कः आदेशः? ढकारादेशः। टवर्गेषु यदि अस्ति, यदि अत्र पश्यन्तु यदि अत्र क ख ग घ अस्ति, पुनः च छ ज झ अस्ति, एवं कृत्वा वयं यदि विविच्य लिखामः चेत् कदापि अस्माकं संशयः न भवति। पुनः टवर्गः अस्ति खलु, पुनः तवर्गः अस्ति, पुनः पवर्गः अस्ति। अस्तु, यदि झय प्रत्याहारे एतानि अक्षराणि आगच्छन्ति, एतेषु यदि कश्चनापि भवति तर्हि अत्र कः कः आदेशः इति पश्यामः। यदि झय प्रत्याहार रूपेण अत्र क ख ग घ भवति तर्हि हकारस्य स्थाने कः आदेशः? वदन्तु। घकारादेशः। स्पष्टं खलु? घकारादेशः। इदानीं च छ ज ध यदि झय रूपेण तिष्ठति चेत् कः आदेशः हकारस्य स्थाने? झकारादेशः। पुनः यदि झय प्रत्याहार रूपेण ट ठ ड ढ एते वर्णाः तिष्ठन्ति चेत् कः आदेशः? ढकारादेशः। अस्तु, तथैव त थ द ध यदि भवति चेत् घकारादेशः। अस्तु, सर्वं हलन्तम् अस्ति इति अवगन्तव्यम्। पुनः प फ व ह यदि झय रूपेण तिष्ठति चेत् कः आदेशः? भकारादेशः। अस्तु, किमर्थं? यतोहि झय प्रत्याहारानन्तरं हकारः अस्ति चेत् तस्य पूर्वसवर्णः भवति विकल्पेन इति उक्तम्। पुनश्च पूर्वस्य सवर्णः चतुर्थाक्षरम् एव तादृशं भवति यस्य प्रकृतिः हकारेण सदृशम् अस्ति, अतः चतुर्थाक्षरम् एव सर्वदा आदेशरूपेण प्रयुज्यते। स्पष्टं खलु? स्पष्टमस्ति? इदानीम् उदाहरणं पश्यामः। अत्र पश्यन्तु, किञ्चित् ग्रन्थं पठामः पूर्वं। पश्यन्तु, झयोः अन्यतरस्याम् इति सूत्रं दत्तं। पुनः लिखन्ति झयः परस्य हस्य वा पूर्वसवर्णः इत्युक्ते झयः परस्य हकारस्य विकल्पेन पूर्वसवर्णः भवति। अयम् अंशः स्पष्टः खलु? पुनः लिखन्ति एते अग्रे नादस्य घोषस्य संवारस्य महाप्राणस्य तादृशो वर्गचतुर्थः इत्युक्ते नादस्य घोषस्य संवारस्य महाप्राणस्य कस्य? हस्य इत्युक्ते हकारस्य बाह्यप्रयत्नानाम् अत्र उल्लेखः क्रियते पूर्वम्। इत्युक्ते नादः अस्ति, घोषः अस्ति, संवारः अस्ति, महाप्राणत्वम् अस्ति अस्य। तर्हि तस्य पृथक् पृथक् कृत्वा लिखितं। संवारस्य हस्य, नादस्य हस्य, घोषस्य हस्य। घोषः का हकारः एव। घोषप्रयत्नः यस्य अस्ति तस्य कृतेपि घोषशब्दस्य प्रयोगः अस्ति। अस्तु, इत्युक्ते यथा हकारस्य संवारप्रयत्नः अस्ति तर्हि संवारः हकारः, एवं प्रकारेण अत्र व्यवहारः कृतः अस्ति। अतः संवारस्य हस्य, पुनः कीदृशस्य हस्य? नादस्य हकारस्य। पुनः कीदृशः हकारः अस्ति? वदन्तु। घोषस्य हस्य। पुनः कीदृशस्य हस्य? महाप्राणस्य हस्य स्थाने
तादृशः आदेशः, तादृशः आदेशः इति तादृशो वर्गचतुर्थः इति उक्तः खलु। इत्युक्ते वर्गचतुर्थः एव तादृशः भवति यस्य नाद घोष संवार महाप्राणत्वं च भवति। इत्युक्ते नादत्वं घोषत्वं संवारत्वं महाप्राणत्वं च वर्गेषु कस्य अक्षरस्य भवति? प्रथमस्य, द्वितीयस्य, तृतीयस्य, चतुर्थस्य वा? चतुर्थस्य भवति। अतः अत्र लिखन्ति नादस्य घोषस्य संवारस्य महाप्राणस्य तादृशो वर्गचतुर्थः। इत्युक्ते यस्य एते बाह्यप्रयत्नाः सन्ति तादृशः एव वर्गस्य चतुर्थाक्षरः आदेशरूपेण अत्र प्रयुज्यते। सम्यक् खलु? पुनः उदाहरणम् अस्ति, उदाहरणं पश्यामः। वाक् अस्ति, पुनः हरिः अस्ति। एतद् मार्जयामि वा? स्पष्टं खलु? स्मरिष्यति? तर्हि उदाहरणम् अस्ति वाक् पुनः हरिः। अस्तु, अत्र सर्वप्रथमम् एतस्य सूत्रस्य अनन्तरं प्रवृत्तिः भवति, किन्तु वाक् शब्दः, वाक् शब्दस्य पूर्वं झलां जशो अन्ते इत्यनेन जष्टं क्रियते। यतोहि वाक् इति पदम् अस्ति, पुनः पदान्ते एतद् विद्यते। अस्तु, झलां जशो अन्ते इत्यनेन पदान्तस्य झलां जष्टं विधीयते खलु। अतः अत्र जष्टं विधास्यते चेत् कः आदेशः वदन्तु? गकारः। तर्हि वाग् इति। अस्तु, एषा अवान्तर प्रक्रिया अस्ति। झलां जशो अन्ते। अस्तु, अनेन ककारस्य स्थाने गकारः जातः। पुनः वाग् हरिः अस्ति। इदानीं पश्यन्तु, गकारः अपि भवति चेदपि भवति, किन्तु यस्य विधेः प्राप्तिः अस्ति स विधिः भवति एव, यदि कश्चन बाधकः नास्ति चेत्। अस्तु, अतः झलां जशो अन्ते इत्यनेन गकारादेशः। पुनः वाग् अस्ति, हरिः अस्ति। अत्र गकारः झय प्रत्याहारे आगच्छति वा? गकारः झय प्रत्याहारे आगच्छति, अतः अयं झय अस्ति इति वक्तुं शक्यते। सम्यक् खलु? झय अस्ति। पुनः तदनन्तरम् अत्र पश्यन्तु, अत्र हकारः अस्ति खलु। हकारः अस्ति खलु, यतोहि ह पुनः अ पुनः र अस्ति, पुनः इ अस्ति, पुनः विसर्गः अस्ति, इत्येवं वर्णविन्यासः अस्ति अत्र खलु। अतः आदौ हकारः। अतः झयः परस्य हकारस्य स्थाने कः आदेशः भविष्यति? पूर्वसवर्णः आदेशः भवति। अस्तु, स च पूर्वसवर्णः कः भविष्यति? गकारः अस्ति, अतः घकारः भविष्यति। पुनश्च अयम् आदेशः विकल्पेन भवति। अस्तु, अतः एकस्मिन् पक्षे घकारादेशः भवति, एकस्मिन् पक्षे च घकारादेशः न भवति। सम्यक्? यदा घकारादेशः भवति इत्युक्ते झयोः अन्यतरस्याम् इत्यत्र अन्यतरस्याम् इति पदमस्ति खलु। अतः विकल्पेन पूर्वसवर्णादेशः। तर्हि यदा घकारादेशः भवति तर्हि वर्णसम्मेलनं कुर्मः चेत् वाक् ग अर्धम् एवं लिखितुं शक्यते। घरिः, घ अनन्तरम् अकारः अस्ति चेत् पूर्णं मिलिष्यते घ रिः। वाघरिः इति घकारं यदा कुर्मः, यदा पूर्वसवर्णः क्रियते तदा एतत् रूपम्। पुनश्च यदा घकारादेशः न भवति चेत् यथावत् तिष्ठति अयम्। अतः वाग्हरिः इति रूपं भवति। अस्तु, एवं प्रकारेण रूपद्वयम् अत्र दत्तम् अस्ति, वाग्हरिः वाग्हरिः। यतोहि विकल्पेन झयः परस्य हस्य पूर्वसवर्णादेशः क्रियते।
सम्यक् खलु? अत्र आम् कश्चन प्रश्नः अस्ति? वाग्हरि इत्युक्ते अत्र हरिशब्दः किम् अस्ति? हरिशब्दः नानार्थकः भवति। अस्य 13 अर्थाः 14 अर्थाः एवं अर्थानां गणना अस्ति। अत्र अस्य वाग्हरिः वदामः चेत् वाचा सिंहः, यः वचनेन बहु वीरता भवति यस्य वचने, तस्य कृते वाग्हरिः इति प्रयोगः क्रियते। वाचा सिंहः इत्युक्ते एवम् उच्यते खलु, अयं सिंहसदृशं वदति, फ्रेंकली वदति, सर्वं स्पष्टतया वदति, स वाग्हरिः इत्युच्यते। वाचा सिंहः इत्यर्थः। अतः वाग्हरिः इत्यर्थः। आं वदन्तु। आम्, तर्हि एतत् किं भवति पश्यन्तु। आम्, झलां जशु अन्ते इत्यस्य प्रवृत्तिं न कुर्मः चेदपि तदेव रूपम्। किन्तु किम् अस्ति, अस्य विषयता अस्ति खलु, अत्र वाग्हरि इत्यत्रापि तदेव रूपं, किन्तु झलां जशु अन्ते इत्यस्य विषयता यदि अस्ति, पुनः कश्चन बाधकः नास्ति, तर्हि तस्य सूत्रस्य प्रवृत्तिः भवत्येव। एतदर्थं झलां जशु अन्ते इत्यस्य प्रवृत्तिः भवति, तदनन्तरम् एव अस्य एतत् कार्यं क्रियते, पुनः पूर्वसवर्णरूपं कार्यं। सम्यक् खलु? अत्र कश्चन बाधकः तु नास्ति झलां जशु अन्ते इत्यस्य। किमिति? किञ्चित् स्पष्टं वदन्तु। अवान्तर प्रक्रिया इत्युक्ते मुख्या तु अस्माभिः एषा प्रक्रिया द्रष्टव्या खलु, झया परस्य हस्य स्थाने पूर्वसवर्ण आदेशः करणीयः। किन्तु अवान्तर इत्युक्ते शब्दसाधनाय अन्यापि मध्ये प्रक्रिया युज्यते, सा अवान्तर प्रक्रिया उच्यते। अस्तु, मुख्य प्रक्रिया या अस्माभिः द्रष्टव्या, ततः अतिरिक्तम् अपि यदि शब्दसाधिका काचित् प्रक्रिया तत्र अन्तर्भवति, तर्हि अवान्तर प्रक्रिया, मध्यस्था प्रक्रिया इति वक्तुं शक्यते। अस्तु अस्तु, अग्रे चलामः। इदानीम् एतत् सूत्रं स्पष्टं खलु? अस्य अन्यानि अपि उदाहरणानि अस्माभिः द्रष्टुं शक्यानि। हिमांशुजी आगताः प्रायः मन्ये। अन्यानि अपि उदाहरणानि वयं द्रष्टुं शक्नुमः। पश्यन्तु, यथा अज्हीनः, अज्हीनं व्यञ्जनम् इति वयं प्रयुञ्ज्महे खलु। अतः अच् अस्ति, पुनः हीनः अस्ति, हीनः। अत्रापि पूर्वं झलां जशो अन्ते इत्यनेन द्रष्टुं क्रियते, तर्हि चकारस्य स्थाने जकारादेशः। इदानीम् अत्र हीना इत्यत्र ह अस्ति, पुनः इ अस्ति, पुनः न अस्ति, अ अस्ति, पुनः विसर्गः अस्ति। अस्तु, तर्हि ज इति झ प्रत्याहारे आगच्छति खलु, अतः अयं झय भवति अत्र। पुनः हकारः अस्ति, अतः हकारस्य स्थाने कः आदेशः भविष्यति? झकारः भविष्यति, पूर्वसवर्ण आदेशः भविष्यति, स च सवर्णः झकारः एव लभ्यते। अस्तु, केन सूत्रेण एतत् कार्यं कृतं? झकारादेशः सूत्रेण, झयोः अन्यतरस्यां। तर्हि अत्रापि एकस्मिन् पक्षे झकारादेशः भवति, एकस्मिन् पक्षे च झकारादेशः न भवति। अतः यस्मिन् पक्षे झकारादेशः, तदानीम् अज्झीनः इति रूपं भवति, अज्झीनः। अस्तु, यस्मिन् पक्षे च झकारादेशः न भवति, तदा अज्हीनः एवं रूपं भवति। अस्तु, सम्यक् खलु? अन्यानि अपि उदाहरणानि अस्माभिः द्रष्टुं शक्यन्ते। तत् शब्दानन्तरं यदि हि अस्ति, तदानीम् अपि हकारस्य स्थाने आदेशः भविष्यति। तद् शब्दानन्तरं हि अस्ति,
धकारादेशः। अस्तु, तवर्गे धकारः एव चतुर्थः तादृश, अतः तद्धि इति रूपमपि भवति, पुनः तद्हि इति रूपमपि भवति। तथैव अपह्रदः, यथा जलाशयाय एषः शब्दः अस्माभिः प्रयोक्तुं शक्यः। ह्रदः इत्युक्ते जलाशयः एव भवति एवं, किन्तु अपह्रदः इति विशेषणं तत्र योजयित्वा शब्दः निर्मितः। अपशब्दः ह्रदः अस्ति। अत्रापि पूर्वं जलांशस्य अन्ते इत्यनेन बकारादेशः, पुनः झयोः अन्यतरस्याम् इत्यनेन हकारस्य विकल्पेन भकारादेशः भवति। सम्यक् खलु? एवं प्रकारेण अस्माभिः तत्र शब्देषु द्रष्टुं शक्यः। अस्तु, अन्यानि अपि उदाहरणानि वयम् अन्वेष्टुं शक्नुमः। एकं पुस्तकं, सन्धिपुस्तकं यत् PDF रूपेण समवाये प्रेषितमासीत्, तत्रापि बहूनि उदाहरणानि दत्तानि सन्ति। ततः अपि वयं द्रष्टुं शक्नुमः। पुनः यत् आम्, तेन तु टेः प्लुतसंज्ञा क्रियते खलु। दूरात् धूते यद् वाक्यं तस्य टेः पृथक्त्वं, तस्य अत्र प्रसङ्गः कुत्र अस्ति? आम्, तत्र आम्, दूरात् धूते च सूत्रे प्रवृत्तिः अस्ति अस्य सूत्रस्य। आम्, पश्यामः, एतत् दूरात् अस्ति, दूरात् पुनः हूते अस्ति खलु, हूते पुनः च अस्ति। एतत् सूत्रं स्मर्यते खलु अस्माभिः, दूरात् धूते च इति सूत्रम्। अत्रापि पूर्वं तकारस्य दकारादेशः भविष्यति। केन सूत्रेण भविष्यति? जलांशस्य अन्ते इत्यनेन। अतः दूरात् पुनः अत्र दकारः झ प्रत्याहारे अस्ति खलु, पुनः हकारः अस्ति, अत्र ह उ अस्ति। अस्तु, पुनः त ए इत्यादिकम् अस्ति खलु। सम्यक्। तर्हि झ प्रत्याहारानन्तरं हकारः अस्ति चेत् अत्रापि अनेनैव सूत्रेण पूर्वसवर्णः। बहु सम्यक् उक्तम्। अस्तु, तर्हि अत्र हकारस्य स्थाने कः आदेशः? धकारादेशः। आम्, सत्यं, धकारादेशः। तर्हि एकस्मिन् पक्षे अयं धकारादेशः भवति, एकस्मिन् पक्षे च धकारादेशः न भवति। यदा धकारादेशः अस्ति तस्मिन् पक्षे अस्माकं सूत्रं लिखितं दूरात् धूते च, दकारे धकारः योजितः, धूते च। अस्तु, दूरात् धूते, पुनः चकारं योजयामः। अथवा दूरात् हूते इत्यपि रूपं भवति, दूरात् हूते। सम्यक् खलु? एवं प्रकारेण अत्रापि रूपद्वयं भवितुम् अर्हति, किन्तु सूत्रे एतद् रूपं दत्तं चेत् एतदेव प्रामाणिकम्। अस्तु, यतोहि सूत्रम् अस्माभिः अङ्गे क्रियते, अतः तत्र सन्धि करणीया एव सूत्रे। सन्धिरहितः प्रयोगः इत्युक्ते पूर्वसवर्णादेशरहितः प्रयोगः तत्र न लेखनीयः। यथा सूत्रस्वरूपम् अस्ति तद्वदेव लेखनीयः, किन्तु अवगन्तव्यं यत् अनेनैव तत्रापि पूर्वसवर्णादेशः भवति इति। सम्यक् खलु? हिमांशुजी उक्तवन्तः खलु एतद् उदाहरणं? किमिति? किं भवतः ध्वनिः बहु अल्पम् आयाति। उपपद्मानीयानाम् ओष्ठौ उपपद्मानीय अस्ति, स तु उपपद्मानीय शब्दः एव अस्ति। अस्तु, उपपद्मानीय संज्ञा शब्दः अस्ति, जिह्वामूल्य उपपद्मानीय इति संज्ञा अस्ति खलु। अस्तु, इदानीम् अस्य अर्थस्य, अस्य सूत्रस्य अर्थः स्पष्टः खलु। अन्यानि उदाहरणानि वयं सङ्कलयितुं शक्नुमः यत्र यत्र लभ्यते। इदानीम् अग्रे सरामः।
अस्माकम् अग्रिमं सूत्रमस्ति षष्ठ्योटि। किं सूत्रमस्ति? षष्ठ्योटि। षष्ठ्योटि। अस्तु, अत्र शः अस्ति, शकारः अस्ति शः, पुनः छः अस्ति, पुनः अटि अस्ति, अटि अस्ति। अस्तु, शः इत्यत्र विसर्गस्य सकारादेशः, पुनश्च श्चुत्वविधानेन अत्र शकारः जातः अस्ति। अस्तु, अस्यापि प्रक्रियां वयं द्रष्टुं शक्नुमः। पश्यामः, किन्तु पूर्वम् अर्थं विचारयामः, ततः परम् एतस्य स्वरूपं द्रक्ष्यामः। पश्यन्तु, अत्र शः अस्ति, शः इति षष्ठी एकवचनान्तं रूपं, पुनः छः इति प्रथमा एकवचनान्तं रूपम्, अटि इति सप्तम्यन्तं रूपम् अस्ति। सम्यक् खलु? अत्र झयोः अन्यतरस्याम् इति सूत्रम् अस्माभिः इदानीं पठितं खलु? किं सूत्रं पठितं? झयोः अन्यतरस्याम्। एतद् यदि विभज्य लिखामः चेत् इतः झयः इत्यस्य पुनः अन्यतरस्याम् इत्यस्य च अनुवृत्तिः भवति। कुत्र? षष्ठ्योटि इति सूत्रे। अस्तु, वा अटि, आम् सत्यम्, अन्यतरस्याम् इत्यस्यापि अनुवृत्तिः भवति। अस्य यदि संख्यां पश्यामः चेत् झयोः अन्यतरस्याम् इति सूत्रानन्तरं साक्षात् षष्ठ्योटि इति सूत्रं पठितम्। कुत्र अस्य क्रमविचारः कुत्र क्रियते अस्माभिः एतद् वदन्तु? सूत्रस्य क्रमविचारः, संख्याविचारः कुतः क्रियते अस्माभिः? अस्य पूर्वत्र सिद्धं नहीं, सामान्येन अष्टाध्यायी संख्यानुसारं वयं वदामः एतत् सूत्रं पूर्वमस्ति, एतत् परमस्ति, प्रकरणानुसारं न वदामः। अस्तु, एतत् सर्वदा अवधेयम्। अतः झयोः अन्यतरस्याम् इति सूत्रस्य संख्यां पश्यामः चेत् अष्टमाध्यायस्य चतुर्थपादस्य द्विषष्टितमं सूत्रमिदमस्ति। पुनः त्रिषष्टितमं सूत्रं तत्रैव अष्टमाध्याये चतुर्थपादे षष्ठ्योटि इति भवति। अतः साक्षात् एतत् सूत्रानन्तरं षष्ठ्योटि इति पठितम्। अतः इतः झयः इति पदं पुनः अन्यतरस्याम् इति पदं पदद्वयम् अनुवर्तते। अस्तु, पुनः भू इति नानुवर्तते, हकारस्य अत्र विषयः न भवति। अत्र पश्यामः, झयः इत्यत्र का विभक्तिः आसीत् वदन्तु? आम्, पंचमी एकवचनं। पुनः अन्यतरस्याम् अस्ति, अतः वैकल्पिकः विधिः अयम्। षष्ठ्योटि इति विधिः अपि विकल्पेन विधानं करोति। इदानीं पश्यामः, शः अस्ति, अतः अस्य कः अर्थः भविष्यति? शकारस्य स्थाने। अस्तु, शकारस्य स्थाने। अतः स्थाने शकारः भवति अस्माकं। पुनः छः इति प्रथमान्तं पदमस्ति, आदेशः अस्ति, आदेशः अस्ति। पुनः अटि इति अस्य कः अर्थः भविष्यति? आम्, अटि परे इत्यपि वक्तुं शक्नुमः। तर्हि परे इति लिखामि अहं केवलम् अत्र। अस्तु, अवगच्छन्तु। परे, अति परे इत्युक्ते अटप्रत्याहारस्थवर्णे परे एवमपि वक्तुं शक्यते। पुनः झयः अस्ति, झयः अस्ति पञ्चम्यन्तम्, अतः अस्य कः अर्थः भविष्यति? आम्, झयः परस्य, झयः परस्य। अस्तु, तर्हि अस्माकं पार्श्वे एतद् अंशचतुष्टयम् आगतं, पुनः अन्यतरस्याम् इति पदमस्ति। अतः अत्र या विधिः जायमाना अस्ति, यः विधिः सा विकल्पेन भवति इति आगच्छति। अस्तु, तर्हि इदानीं सम्मिल्य पश्यामः एतत् एकत्रीकृत्य। झयः परस्य, झयः परस्य शकारस्य स्थाने छकारादेशः अटिपरे।
इत्युक्ते शकारस्य स्थाने छकारादेशः अनेन क्रियते, अतः स छकारादेशः विकल्पेन करिष्यते इति स्पष्टम्। किन्तु शकारः कीदृशः भवेत्? झयः झय प्रत्याहारस्थ वर्णानन्तरं भवेत्, पुनः तदनन्तरम् अपि अट् प्रत्याहारस्थ कश्चन वर्णः भवेत्। अस्तु, एतदायाति झयः परस्य शकारस्य अटि परे छकारः आदेशः एवं वक्तुं शक्यते। सम्यक् खलु? इदानीम् अस्य स्थितिं पश्यामः, का परिस्थितिः अत्र उत्पद्यते। पश्यन्तु, अत्र झय भवेत्, झय अपेक्षितं, दृश्यते खलु? झय अपेक्षितं, पुनः अत्र शकारः भवेत्, पुनः एतत् मार्जयामि चेत् हानिः नास्ति। अतः शकारः भवेत्, पुनः अत्र किं भवेत्? इतः परं किं भवेत्? अत्र वदन्तु, अट् भवेत्। यदि एवम् अस्ति चेदेव शकारस्य स्थाने कः आदेशः भविष्यति? छकारः आदेशः भविष्यति। अस्तु, इयमेव परिस्थितिः अस्ति सूत्रस्य अस्य। एतत् स्पष्टं खलु? पदार्थः स्पष्टः? अस्तु, इदानीं किञ्चित् अत्र सन्धिविचारं कुर्मः, यतोहि अस्माभिः पठितम् अस्ति। एकं सूत्रम् अहं वदिष्यामि, पुनः भवन्तः वक्तुं प्रभवन्ति। शश् छोटी अस्ति, अस्ति खलु? अत्र शः अस्ति, शः अस्ति, पुनः छः अस्ति। अत्र पश्यन्तु, अत्र एकं सूत्रम् अस्ति, विसर्जनीयस्य सः इति विसर्गसन्धिप्रकरणे आयास्यति। तेन अत्र सकारादेशः क्रियते, अतः शस् इति भवति। अस्तु, विसर्गस्य सकारादेशः क्रियते। पुनः अत्र सकारः अस्ति, अत्र छकारः अस्ति। विसर्गम् इदानीं त्यजामः। इदानीं सकारः अस्ति, छकारः अस्ति चेत् कस्य सूत्रस्य विषयः आगच्छति? नहीं, अत्र एतत् सूत्रे आम् स्तोश्चु नाश्चु इत्यस्य, यतोहि सकार तवर्गे परे यदि शकार चवर्गः अस्ति चेत् अस्य ष्टुत्वं भवति खलु, स्तोश्चु नाश्चु इत्यनेन। प्रथमं सूत्रमेव प्रायः एतदस्ति हलसन्धिप्रकरणस्य। अस्तु, स्तोश्चु नाश्चु इत्यनेन अत्र ष्टुत्वं क्रियते, तर्हि सकारस्य स्थाने कः आदेशः? शकारादेशः। अतः शश्च इति अस्ति। पुनः विसर्गस्य ओकारादेशः, पुनः अटि अस्ति। अत्र ओ भवति, छो इति पुनः अटि अस्ति। अत्र कस्य विषयः आगच्छति वदन्तु? पदान्त एङ् अस्ति अत्र खलु, यतोहि छ इति पदम् अस्ति, छु इति विसर्गस्य स्थाने एव ओकारादेशः, अतः पदान्त एङ् अस्ति। अतिपरे किं भविष्यति? अत्र पूर्वरूपं भवति। तर्हि पूर्वरूपं भवति चेत् अवग्रहः युज्यते खलु, अतः छो अटि, छोटि इत्येवं लिख्यते। इत्येवं प्रकारेण शश्छोटि, शश्छोटि इति सूत्रस्य स्वरूपम् अस्ति। पुनः अस्य परिस्थितिः एवम् अस्ति। अस्तु, एवं भवति चेत् शकारस्य स्थाने छकारादेशः विकल्पेन भवति। एकस्मिन् पक्षे छकारादेशः भवति, एकस्मिन् पक्षे च न भवति। एतदेव उच्यते शश्छोटि इति सूत्रेण। अस्य उदाहरणं पश्यामः। अत्र पश्यामः, पूर्वं ग्रन्थे किं लिखितं? शश्छोटि इति सूत्रमस्ति। ततः परम् अस्य वृत्तौ यः अर्थः लिखितः, झयः परस्य। एतत् झयः इति पदं कुतः आगतम् इति ज्ञातवन्तः खलु? कुतः आगतम् एतत्? झयोः अन्यतरस्याम् इति सूत्रात्। अतः झयः परस्य, पञ्चम्यन्तम् अस्ति, अतः झयः परस्य। पुनः शस्य इत्युक्ते शकारस्य। शः वदामः चेत् एतत् पश्यन्तु, शः अस्ति खलु,
स्यः इति शकारस्य षष्ठ्यन्तं रूपं हलन्तस्य। पुनः शस्य यदि लिखामः चेत अत्र यदि उच्चारणार्थकम् अकारं योजयामः, श इति उच्चारणाय यदि अकारं योजयामः तर्हि शस्य इति रूपं वयं लिखामः अत्र। अस्तु, अतः शस्य इति लिखितं। झयः परस्य शस्य पुनः छो, छो इत्युक्ते छः आदेशः इत्युक्ते विसर्गस्य अत्र ओकारः जातः अस्ति। एषा प्रक्रिया अस्माभिः विसर्गसन्धिप्रकरणे स्पष्टतया ज्ञास्यते, कुत्र ओकारः भवति कुत्र न भवति इति। अस्तु, पुनः छो वा, वा इति पदं कुतः आगतम्? झयोः अन्यतरस्याम्। अस्तु, इतः अन्यतरस्याम् इति पदम् आगतं, तस्यैव बोधकः अत्र वा इति पदम् अस्ति। पुनः अटि इति सूत्रे एव वर्तते, अतः झयः परस्य सस्य छो वा अटि, अटि इति उक्तं केवलम्। अटि इति सप्तम्यन्तम् उक्तम्, एतेनैव अस्माभिः ज्ञेयम् अटि परे इति। अस्तु, पुनः तद् शिवः इत्यत्र। अस्तु, एतत्र अत्रापि पश्यन्तु, अत्र प्रक्रिया अस्ति काचित्, इत्युक्ते सूत्रत्रयस्य प्रवृत्तिः अस्माभिः द्रष्टव्या, तस्य बाध्यबाधकभावश्च द्रष्टव्यः। अतः एतस्य उदाहरणं वयं श्वः विचारयामः। अस्तु, सम्यक् खलु? एतस्य उदाहरणं श्वः विचारयिष्यामः। अत्र सूत्रत्रयम् आगच्छति। खरिच इति सूत्रस्यापि विषयः भवति, षष्ठोटि इत्यस्यापि विषयः अस्ति, पुनश्च एकम् इतोपि सूत्रम् अस्ति, अस्माकं स्तोश्चुनाश्चु इति सूत्रं यत् पठितम् आसीत्, तत्र त्रयाणां मध्ये कस्य पूर्वं प्रवृत्तिः किमर्थं च इति अस्माभिः श्वः ज्ञास्यते एतस्य उदाहरणविचारक्रमे। अस्तु, अद्य अत्रैव विरमामः। प्रश्नाः सन्ति चेत् पृच्छन्तु।